ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ध्यानम् सिन्धूरारुणविग्रहाम् त्रिणयराम् माणिक्यमौलिस्फुरत्तारनायकशेखराम् स्मितमुखी मापि हि नवोक्षोरुहाम् पाणिभ्या मलिपूर्णरत्नजकम् रक्तोत्पलम् बिभ्रतीम् सौम्याम् रत्नगडस्थरक्तचरणाम् ध्यायेत्परामम्बिकाम् अरुणां करुणातरङ्गिताक्षीम् धृतपाशाम् कुशपुष्पपा न चापाम् अनिमाधिभिरावृताम् मयूखैः अहमित्येव विभावये भवानीं ध्यायेत् विकसितवदनां विकसितवदनाम् हेमाभां हेमाभाम् पीतवस्त्राम् सर्वालङ्कारयुक्ताम् सकलमभयदां भक्तनम्राम् भवानीम् श्रीविद्यां श्यान्तमूर्तिम् सकलसुरसुतां सर्वसम्पत्प्रदात्रीम् सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकाम् समन्दरहसिते क्षणाम् सचर चापपाशाङ्कुशाम् अशेषजनमोहिनीमरुणमाय जपाकुसुमभासुराम् जपविधो स्मरेदम्बिकाम् ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुज्जता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराम् कुशोज्ज्वल मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरा मज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागा सौगन्धिकिलसत्कचा कुरुविन्दमनिश्रेणीकनत्कोटीरमण्डिता अष्टमीचन्द्रविभ्राजा दलिकस्थलशोभिता मुखचन्द्रकलङ्काभा मृगनाभिविशेषक वदनस्मर माङ्गल्या गृहतोरणचिल्लिका वक्त्रलक्ष्मीपरीवाहाचलन्मीनाभलोचना नवचम्बकपुष्पाभा नासा दण्डविराजिता ताराकान्ति तिरस्कारी नासाभरणभासुर कदम्बमञ्जरे क्लुप्ता कर्णपोरमनोहर ताटङ्कयुगले भूता पद्मरागशिलादर्शा परिभाविकपोलभूः नवविद्रुमबिम्बश्रैण्यः कारीरदनच्छदा शुद्धविद्याम् कुराकारा द्विजपङ्क्तिद्वयोज्ज्वल कर्पूरवीटिकामोदा समाकर्षदिगन्तर निजसल्लापमाधुर्या विनिर्भस्थितकच्छबी मन्दस्मितप्रभापूरा मज्जत्कामेश मानस अनाकलितसादृश्य चुबुकश्रीविराजित कामेशबद्धमाङ्गय्या सूत्रशोभितकन्दर कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रेवेयचिन्ताकलोलमुक्ताफलान्विता का कामेश्वरप्रेमरत्नमनी प्रतिपनस्तनी अलक्षरोमलताधारता समुन्नेयमध्यमा स्तनभारदलन्मध्या पट्टबन्ध्रवलित्रया अरुणारुणकौसुम्भा वस्त्रभास्पत्कटीतटी रत्नगिङ्गिनिकारम्या रसनादामभूषित कामेशज्ञातसौभाग्या मार्दवोरुद्वयान्वित माणिक्यमकुटाकारा जानुद्वयविराजित इन्द्रगोपपरिक्षिप्ता स्मरतो नाभजङ्गिका को गोढगुल्फा कोर्मपृष्ठा जयिष्णुप्रपदान्विता न खदीदिति सञ्चन्ना नमज्जनतमोगुण पदद्वयप्रभाजाला पराकृतसरोरहा सिञ्जानमनिमञ्जीरमण्डितश्रीपदाम्बुजा मरालीमन्दगमनामहालावन्यशेबदिः सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्गस्ता शिवा स्वाधीनवल्लभा सुमेरुशृङ्गमध्यस्था श्रीमन्नकरणायिका चिन्तामणि गृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माडभीसंस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगनसङ्घाता स्तूयमानात्मवैभव भंडारुरवधोजुक्कासेता सकी सरूा सिंधूरव्रजसेताता अश्वाढ़ाधिष्टिताकोटिकोटिरावृता अश्वा, चक्रराजरधारूढ़ सर्वायुधपरीता गेयचक्रधारूढ़ मंत्रिणीपरी सेविता किचक्रधारूढ़ दंडनाथ पुरस्कृता ज्वाला मलिनी कािप्ता बन्नी प्राकार मज्जगा भण्डसैन्यवधोद्युक्ता सिक्तिविक्रमहर्षित नित्या पराक्रमाटोपानिरीक्षणसमुत्सुका भण्डपुत्रवधोद्युक्ता बाला विक्रमनन्दित मन्त्रम् विरचिता विषङ्गवततोषित विशुक्रप्राणहरण वाराही वीर्यनन्दित कामेश्वरमुखालोका कल्पितः श्रीगणेश्वर महागणेशनिर्भिग्ना भण्डासुरेन्द्रनिर्मुक्ता शस्त्रपर्चस्तवर्षिणी कराङ्गुली नखोत्पन्ना ना नारायणदशाकृतिः महापाशुपदास्त्राग्निर्धग्धासुरसैनिक कामेश्वरास्त्रनिर्धग्धा सभण्डासुरसून्यक ब्रह्मोपेन्द्रमहेन्द्रादिदेवसंस्तुतवैभव हरणेत्राग्निसन्धग्धा कामसञ्जीवनौषधिः श्रीमद्भागवकूटैका स्वरूपामुखपङ्कज कण्ठादः कटिपर्यन्त मज्जकोटस्वरूपिणि शक्तिकूटैकतापन्या कच्छदो भागधारिणी मूलमन्त्रात्मिका मूलकूटत्रयकलेबरा कुलामृतैकरसिका कुलसङ्केतपालिनि कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचारतत्परा मूलाधारैकनिलया ब्रह्मग्रन्थि विभेधिनि मणिपूरान्तरुदिता विष्णुग्रन्थे विभेधिनि आज्ञाचक्रान्तरालस्था रुद्रग्रन्थे विभेधिनि सहस्राराम्बुजारूढा सुधासाराभिवर्षिणि तटिल्लता समरुजेषक्रो पिलंस्थिता महाशक्ति सनीयसी भवानी भावम्य भव्यकुटारिक्रिया भद्रमूर्तिर्भक्सौभाग्यदानी भक्ति भक्तिवश्या भयावह शाभवी शाज्या शर्वाणी शर्मदाइनी शांकी श्रीकी साध्वी शरश्चंद शातोदरी शान्तिमती निराधारा निरञ्जन निर्लेपा निर्मला निच्च निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवज्या निरन्तर निष्कारणा निष्कलङ्का निरुपाधीनिरीश्वर निरागारागमधना निर्मदामदनाशिनी निश्चिन्ता निरहङ्कारा निर्मोहामोहनाशि निर्ममा मे निपापनाशिनी निक्रोधा निर्लोभा लोभनाशिनी निशंशया संशय निर्भवानाशिनी निराबाधा निराबाध निर्भेधादनाशिनी निर्नाशा मृत्युमद निष्क्रििया निष्प्रह निस्तुला नीलचुकुरा निरपाया निरच्चय दुर्लभ दुर्ग दुर्गा दुख हे सुख दुष्टदूर दुराचारसमनी दोषभज्यत सर्वज्ञासान्द्रकरुणा समानाधिकवज्यत सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मणि महेश्वरी महादेवी महालक्ष्मी मृडप्रिया महारूपा महापूज्य महापातकनाशिनी महामाया महासत्पा महाशक्तिर्महारतिः महाभोगा महेश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगीश्वरेश्वरी महातन्त्रा महामन्त्रा महायन्त्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वरमहाकल्पा महाताण्डवसाक्षिणी महाकामेशमहिषी महात्रिपुरसुन्दरी चतुष्टश्च उपचाराज्या मनुविद्या चन्द्रविद्या मनुविद्याचन्द्रविद्याचन्द्रमण्डलमध्यग चार चारुप चुहासा चारुचंद्रकलाधरा चरा चर जगन्नाथा चक्रराज निकेतना पावती पदन पदरागसम भेता सनासीना पंच ब्रह्मस्वू चिन्मयी परमांद विज्ञान घनू ध्यान ध्यात्येयू धर्मा धर्म विभज्यता जागरणी स्वपं तैजसत्मक सुप्ता प्राज्ञात्मिका तुल्या सर्वावस्था विवर्ज्यता सृष्टिकर्त्री ब्रह्मरूपा गोप्तै गोविन्दरूपिणि सम्भारिणि रुद्ररूपा तिरोधानकरीश्वरी सदा शिवानुग्रहधा पञ्चकृत्यपरायणा भानुमण्डलमध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभसहोदरी उन्मेष निमिषोत्पन्ना विपन्नभुवनावलिः सहस्रशीर्षवदना सास्ट्रा सहस्राक्षी सहस्रपात् आब्रह्मकीटजनने वर्णाश्रमविदायिनी निजाज्ञा रूपनिगमा पुण्यापुण्यफलप्रदा श्रुतिसीमन्तसिन्धूरे कृतपादाब्जदूलिका सकलागमसन्दोहशुक्तिसम्पुटमौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अम्बिका हरिब्रह्मेन्द्रसेविता नारायणी नादरूपा नामरूप ह्रींकी ह्रीमती हृद्या हेयोपादेयजताजराजाचिता राी रम्याजीवोचना रंजनी रमणी रियानत्किकिखला रागेन्दुनतूपारत प्रिया रक्षाकी राक्षसी रामणलपट कामिया कामकलारूपा प्रिया कल्याणी जगती कंदा करुणा रससागर కళావతీ కలాప కాదంబరి ప్రియా వరద వామన వారుణీ మదపిల విశ్వాదవేద్యా వింధ్యాచల నివాసిని విధాీ వేదజనని విష్ణుమాయా విలాసిని క్షేత్రస్వపా క్షేత్రేసి క్షేత్రక్షేత్రలి క్షయవృద్ధే వినిర్ముక్ క్షేత్రపాల సమర్చి विजया विमला वंद्या बंदा रुजनवत साला वाग्वादिनी बामकेशी वन्य मंडल आवासिनी भक्तिमत्कल पल दिका भजोपा शिवेमोचनी समुद्रता प्रवर्तिका ताबत्रया संतप्ता समाहलादन चंद्रिका तरुणी ताबाजा राज्य तनुमत्या तमोपहम चितिस्तद पल रक्षाज्ज्देकरस्फरुपिनी स्वात्मानन्दलवीभूता ब्रह्माद्यानन्दसन्ततिः परा वृचुच्यते रूपा पश्यन्ते परदेवता मध्यमा वैखरीरूपा भक्तमानसहंसिका कामेश्वरप्राणनाडीकृतज्ञा कामपूजिता श्रृङ्गारससम्पूर्णा जया जालन्धरस्थिता वोढ्यानपीठनिलया बिन्दुमण्डलवासिनी अहो सद्यप्रसादिनी विश्वसाक्षिणि साक्षिवर्जिता षडङ्गदेवता युत्का षाड्गुञ्जपरिपूरिता नित्यत्कीर्णा निरुपमा निर्वाणसुखदायिनी नित्या षोडशिकारूपा श्रीकण्ठार्दशरीरिणि प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणि व्यापिनी विविधाकारा विद्या अविद्या महाकाश नयनाकुमद्लाद कौमी भक्तमो भेदा भादुसति शिवदूती शिवाध्या शिवमूर्ति शिवंक शिव प्रिया शिवपरा शिषे शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोभाचा मगोचरा चिशि रूपा जलशक्तिरात्म गायत्री व्याहृति संध्याजंदेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निःसीमहिमा निश्चयौवनो मदशालिनी मदघूर्नितरक्ताक्षी मदपाटलगण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्पे कुशला कोमलाकारा कुरुकुळ्ळ्ळ्ळा कुलेश्वरी कुलकुण्डलया कौलमार्गतत्परसेविता कुमारगणनाधाम्बा तुष्टिपुष्टिर्मतिद्रुति स्वस्तिमते तेजोवती ते तेजोवतीनयना लोलाक्षी काम मालिनी हंसिनी माता मलयाचलवासी सुमुखी नलिनी शुभ्रो शोभना सुरनायिका कालकंठी कांतिमते क्षोभिनी सूक्ष्मिणी वज्रेश्वरी वाम देवी वयोवस्ता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्वनी विशुद्धिचक्रलया रक्तवर्णतिचना खट्वांगादिप्रहरण वदन समता समन्विता न प्रिया तोस्थाशुलोक भयंकरे अमृतादि महाशक्ति समृता ढाकिरी अनाहताजनल श्यामदन संस्थिता कालरात्रादि शक्तोघा वृता स्निग्धोदन प्रिया महावीरेन्द्रवरदाराकिञ्यम्बा स्वरूपिणी मणिपूराज्जनलया वदनत्रयसंयुता वज्रादिकायुधोपेता डामर्यादिभिरावृता

मूलाधाराम्बुजारूढः पञ्चवक्त्रास्ति संस्थिता मुद्गोधना सक्तचित्तः सा किञ्जम्बा स्वरूपिणी आज्ञाचक्राब्जनलया शुक्लवर्णा षडानना मज्जा संस्ता हंसवती मुक्तिशक्ति सन्वता हरिद्राणकिपधारिणी सहस्रदल पद्मर्णोपशो सर्वायुधरा सर्वा शुक्ल संस्थिता मुखी सर्व धन प्रेतजत्ता याकिंज्यंबास्वी स्वाहा स्वधा मतिर्मेधा स्वधातिमृति ऋणुतमा पुण्यकर्ति पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजाचिता बंधमोचनी बंधुराल विमर्श रूपिणी विद्या वेदादि जगत्सो सर्व्याधि प्रशमनी सर्वृत्यु निवारणी अग्रगण्याजंचकलिकलमशनाशिनी काच्यायनी कालहंत्री कमलाक्षा निषेवित तांबूलपूर्त मुखी दाड़िमी कुसुम प्रभ मृगाक्षी मोहिनी मुख्या मृडानी मित्रूपिणी निश्चतृप्ता भक्त निधि मैत्रादिवासना लभ्या महाप्रलयसाक्षिणि पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणि माध्वीपानालसा मत्ता मातृकावर्णरूपिणि महाकैलासनिलया मृणालमुदुदोर्लता महनीयादया मूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या, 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 काम श्री विद्या त्रिकूटा कटाक्षकिङ्गरी भूता कमला कोटिसेविता शिरस्थिता चन्द्रनिभा पालस्तेन्द्रधनुप्रभा हृदयस्तारविप्रेक्षा त्रिकोणान्तरदीपिका दाक्षायिनी दैत्यहन्त्री दक्षयज्ञविनाशिनी दराम् दोलतदीर्घाक्षीदरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिग् गोमाता गुहजन्म गो भोः देवेशी दण्डनीतिस्ता धाराकाशरूपिणी प्रतिबन्मुक्षराकान्तातिथिमण्डलपूजिता कलात्मिका कलानाधा काव्यालापविनोदिनी स चामरमावाणी सव्यदक्षिणसेविता आदिशक्ति रमेयात्मा परमापावना कृतिः अनेककोटिब्रह्माण्डजननी दिव्यविग्रह क्लिङ्कारी केवला गुह्या कै कैवल्यपददायिनी त्रिपुरात्रि त्रिजगद्वन्द्या त्रिमूर्ती त्रिदशेश्वरी त्रिक्षरी दिव्यगंधार उमा कांचितिता तनया गौरी गंधर्व सेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधी ध्यानगम्याेज्या ज्ञानद ज्ञान विग्रह सर्वेदेद्या सनंदस्विणी लोपाल मुद्राचिता लीलाक्लुप्तब्रह्मा अदृश्यादृश्यरहताज्यता योगिनी योगदा शक्ति योगानंदयधर इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा लोकयात्रा सतसत्रूपधारिण अष्टूर्तिरजाजोकिनी भूमूपावतावैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्त्मक बृहती ब्राह्मणी ब्राह्मे ब्रह्मान भाषारूपा बृहत्सेना भावा भाव विभज्यता सुखा शुभकरि शोभना सुलभागति राजरी राज्यदानी राज्यवल राजपीठा राज्यलक्ष्मी राज्यल कोशनाथा चुंगबेशम्राज्यदानी सच्चा सागर मेखला दीक्षितादैत्यसमनी सर्वलोकवशङ्करी सर्वाद्धात्रे सावित्री सच्चिदानन्दरूपिणी देशकालापरिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बागुष्यरूपिणि सर्वोपाधिविनिर्मुक्ता सदा शिवपरिव्रता सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणि कुलोत्तीर्णा भगाराध्या मायामधुमतीमही गणाम्बा राज्या कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रेऽसी दक्षिणामूर्तिरूपिणि सनकादिसमाराज्या शिवज्ञानप्रदायिनी चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायणप्रीता नन्दिविद्यानटेश्वरी मिथ्या जगदधिष्ठानामुक्तिदामुक्तिरूपिणि लास्यप्रिया लैगरीरत्यारम्भादिवन्दिता भदा वसुष्टि पापार्य दवा नौर्भाग्यतूलवा तूला, तूला जराद्भार विप्रभा भाग्याद्धंद्रिका भक्तचि घना घना रोगपर्वतंभ मृत्युदारुकुटारिका महाकाली महा महाग्रासा महाशना अपर्णा चंडिका चंडमुंडा सरिशोदिनी क्षरा सर्वलोकेशी विश्वधारिणी त्रिवर्ग धात्री सुभगा तयंबि त्रिगुणात्का स्वर्गापर्गदुद्धा जपुष्प निभातिवतीधरा यूपा प्रिय व्रत दुराज्याराधर्ष दुरा पाटलीकुसुमिया महती मेरुनिलया मंदारकुसुम प्रिया वीराराज्या विराट्रूपजा विश्व मुखी पृत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्ताण्डभैरवा राज्यामन्त्रिणी न्यस्त्यराज्यधूः त्रिपुरेशी जयत्सेनानिस्त्रे गुञ्जापरापर सत्यज्ञानानन्दरूपा सामरस्य परायण कपर्दिनी कलामाला कामधुक् कामरूपिणी कलानिधिः काव्यकलारसज्ञारससेवदिः पुष्टा पुरातना पूज्यापुष्करा पुष्करे क्षण परञ्ज्योतिः परम् परमानुः परात्परा पाशहस्ता पाशहंत्रे विभेदिने मूर्ता अमूर्ता न्यतृप्ता मुनिमान सहंसिक सत्यव्रता सत्यूपयानी सती ब्रह्मा ब्रह्मजननी बहुबुर्चिता प्रदिष्टा प्रचंडाजा प्रतिष्ठा प्रकटाकृति प्राणदात्री पंचा सत्ठ विश्रृंखला वीरमाता वीरमाताय्रसोर ముకుందా మునిలయా మూల విగ్రహి భావ్ఞావీ భవచక్రప్రవర్తిని ఛందస్సారా శాస్త్రసారా మంత్రసారాతరీ ఉదారకీర్తిరుద్ధామా వైభవావర్ణూ జన్మమృత్యూ జరాదన విశ్రాంతిని సర్వోపనిషదుద్ సాధ్యతీతకలాత్కా గంభీరా గగనాస్థా గర్వితోుపా कल्पना कांता कल्पनाहिता का मुक्ता कामकेली तरंगिता कनत्कनकताटंका लीला विग्रहधारिणी अजाक्षयुक्ता मुग्धा क्षिप्र प्रसादिनी अतर्मुखा साराज्या बहिर्मुर्लभावर्ग निलया त्रिस्ता त्रृप्रमाि निरामया निरालंबा स्वात्मा सुधा स्मृति संसार पंकना सुद्रण पंडित यज्ञ यज्ञकर्तृ यजमस्वू धर्माधारा धनाध्यक्षा धनधान्य विवर्धि विप्रििया विप्रूप विश्व्रमणकारिण विश्वग्रसाद्रोमा वैष्णवी विष्णु अयोनिर्लया कूटस्थाकु वीरगोष्ठिप्रििया वीरा नैष्कैनाद विज्ञानकलणाकल्याविदग्धा वैन्दवासना तत्पाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदाशिवकुटुम्बिनि सव्यापसव्यमार्गस्था सर्वापद्यनिवारिणि स्वस्ता स्वभावमधुरा धीरा धीरसमर्चिता देर चैतन्यार्घ्यसमा राज्य चैतन्यकुसुमप्रिया सदोदिता सदा दुष्टा तरुणादिच्चपाटला दक्षिणा दक्षिणा राज्यादरस्मेरमुखाम्बुज कौलिनी केवला नर्घकैवल्यवददायिनी स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभव मनस्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिनी प्रगल्भा परमोदारः परामोदा मनोमयी व्योमकेशी विमानस्था वज्रणी वामकेश्वरी पंचयज्ञ प्रिया पंच प्रयत मंचादिनी पंचमी पंच पंच, पंच संख्योपचारिणी शाश्वती शाश्वत्या शर्मदा शंभुमोहिनी धरा धरसुता धनिया धर्म धर्मर्धि लोकातीता गुनातीतातीता शमका बंधूकुसुमृक्षा बालाली विनोदिनी सुमंगली सुखखरी सुख्या सुवासिनी सुवासिन्यर्चन प्रीता शोभना शुद्धमानसा बिन्दुतर्पणसन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराज्या त्रिपुरा श्रीवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिकण्ठेशी त्रिगुणाम्बा त्रिकोनघ अनघाद्भुतचारित्रा वाञ्छितार्धप्रदायिनी अभ्यासादिशयज्ञाता श्रद्वादीतरूपिणी अव्याजकरुणामूर्तिरज्ञानद्वान्तदीपिका आबालगोपविदिता सर्वानुल्यङ्घासन श्रीचक्रराजनलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवा ललिताम्बिका एवम् श्रीलितादेव्या नाम्नाम् साहस्रकम् जगुः इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीव अगस्त्यसंवादे श्रीललितारहस्यनामसाहस्रस्तोत्तरकदनम् नाम द्वितीयोऽध्यायः सर्वम् श्रीमातृस्वरूपिणी ललितातुपुरसुन्दरी देवी चरणारविन्दार्पणमस्तु ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः